अथ हरिभक्ताष्टकं श्रीमद्वशुद्धराद्धान्तभूमयोद्धृतनियमयः महान्तो हरिसन्तोषकराः क्लेशहरा मम रुक्षाघक्षालने दक्ष मोक्षदादोक्षजिक्षणाः रक्षेर्लक्षा विपक्ष क्षयर्यक्ष परपक्षकाः स्वदया निदयो मोक्षावदयो विजितादयः हरिसन्निधयो ज्ञानेषु दयं बुधयो गुणैः अञ्जनाप्तचित्पुञ्जाक्षञ्जना जनरञ्जनाः निरञ्जनाः कञ्जना भव्यञ्जना भवभञ्जनाः वृत्यन्तः स्वान्तवृत्यन्तः सन्तो हन्तोज्जिता हरिं भजन्तोऽन्यत्यचन्तस्ते यतयो गतयो मम सदा शास्त्रविचारस्तान् सदा शास्त्रजये पटून् सदा शास्त्रविचारस्तान् सदा शास्त्रपयोत्सतः अलं पटादिविषयैरित्यलम्पटमानसान् अनलङ्कुर्वतः स्वाङ्गमनलं कुर्वतो द्विषाम् भ्रमतो भ्रमतो देशं नमतोदयं गुरून् विद्यागुरून् सर्वान् स्मरध्वं स्मरतो हरिं हरिभक्ताष्टकं दृष्टादृष्टसर्वेष्टपुष्टिदम् इति न वादिराजेन रचितं सर्वदा पठेत् इति श्रीवादिराजेति विरचितं हरिभक्ताष्टकम्।